इति त्वयि रसाकुलं रमितवल्लभे वल्लवाः कदापि पुरमम्बिकाकमितुरम्बिका कानने समेत्य भवता समं निशि निषेव्य दिव्योत्सवं सुखं सुषुपुरग्रसीत् व्रजपमुग्रनागसदा तमुन्मुखमतोन्मुखैरभिहतेऽपि तस्मिन् बलात् अमुञ्चति भवत्पदे न्यपति पाहि पाहीति तैः तदा खलु पदा भवान् समुपगम्य पस्पश्यतं बभौ स च निजां तनुं समुपसाद्य वैद्याधरीं सुदर्शनधर प्रभो ननु सुदर्शनाख्योऽस्म्यहं मुनीन् क्वचिदपाहसन्त इह मां व्यदुर्वाहसं भवत्पदसमर्पणादमलताङ्गतोऽस्मित्यसौ सुवन्निजपदं ययौ रजपदं च गोपामुदां कदापि खलु सीरिणा विहरति त्वयि श्रीजनैः जहारधनदानुगस्सखिलशङ्खचूडो भलाहम् अतिद्रुतमनुद्रुतस्वमतमुक्तनारीजनं रुरोजितशिरोमणिं हलभृते च तस्याददाः दिनेषु च सुहृज्जनैः सह वनेषु लीलापरं मनोभवमनोहरं रसितवेणुनादामृतं भवन्तममरीदृशाममृतपारनादायिनं विचिन्त्य किमु नालपन् विरहतापिता गोपिकाः भोजराजभृत कस्पत कश्चित् कष्टदुष्टपथदृष्टिररिष्टः निष्ठुराकृतिरपष्टुनिनाद तिष्ठते स्म भवते वृषरूपीं शाक्वरोत जयति त्रुटिहारि मूर्तिमेष बृहतीं प्रददानः पङ्क्तिमाशु परिगूह्य पशूनां छन्दसामितिमवाप भवन्तं तुङ्गशृङ्गमुखमाश्वभियन्तं सङ्गृह्य रभसादभियन्तं भद्ररूपिमपि दैत्यमभद्रं मर्दयन्नमदयसुरलोकं चित्रमद्य भगवन् वृषघातान् सुस्थिराजनिरुषस्थितिरुर्व्यां वर्धते च वृषचेतसि भूयात् मोदयेत्यभिनीतोऽसि सुरैस्त्वम् औक्षकाणि परिधावत दूरं वीक्षतामयमिहोक्षविभेदी इत्थमातः हसितैः सह गोपैः गेहगस्त्वमववात पुरेश चित्तमातः हसितैः सह गोपैर्गेहगस्त्वमववात पुरेश।